Jai Shri Krishna. The 13th Dashakam is composed in the Vrittam called Shikarini. It has 17 letters in each pada with a pass at the end of each 6th and 11th letter. हिरण्याक्षन्तावत् वरदभवधन्वेषणपरं चरन्तं सांवर्ते पयसि निजजङ्गापरिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचेनन्दन् तनुजमपि निन्दं स्तव फलम् समायावी विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः न धन्क्वासौ क्वासाविति स मुनिना दर्शितपथः भवन्तं सम्प्रापद्धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तं दितिसुतमवज्ञाय भगवन् महीन्द्रष्ट्वा धंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुखयुक्ता मृदविदौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदः नियुद्धेन क्रीडन् घटघटरवोद्घुष्टवियता रणालोकौत्सुक्यात् मिलति सुरसङ्गे द्रुतममुं निरुन्ध्यासन्ध्याथ प्रथममिति धात्रा जगदिशे गधोन्मर्धे तस्मिंस्तव खलु गदायान्दिति भुवः गदाघाताद्भूमौ झटिति पतितायामहः भोः मृदुस्मेरास्यस्त्वन्तनुजकुलनिर्मूलनचनं महाचक्रं स्मृत्वा करभुवि दधानोरुरुचिषे ततः शूलङ्कालप्रतिमऋषिदैत्ये विसृजति त्वयिच्छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु विदुदंस्त्वां समतनोत् गलन्माये मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे विततनघनरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्तमसुरं कराग्रेण स्वेन श्रवणपदमूले निरवधिः महाकायः सोऽयं तव करसरोजप्रमथितः गलद्रक्तो वक्त्रा तपतदृशिभिश्लाघितहतिः तथा त्वामुद्धाम प्रमदभरविद्योतिहृदया मुनीन्द्रासान्द्राभिः स्तुतिभिरनुवन्नद्वरतनुम् त्वचिच्छन्धो रोमस्वपि कुशगणश्चक्षुषि धृतं चतुर्होतारोऽङ्ग्रौ सुग्रपि वदने चोदरैडा ग्रहाजिह्वायान्ते परपुरुषकर्णे च चमसा विभो सोमो वीर्यं वरदगलदेशेऽप्युपहतः मुनीन्द्रैरित्यादिस्तवनमुखैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्त सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते. Thanks for watching. Let's continue the spiritual journey. Jai Shri Krishna.